तर्हि शाब्दबोधरूप कार्यं प्रति वृत्तिज्ञानस्य कारणता प्रतिपादिता। तस्मात् घटमानय इत्यादि वाक्यश्रवणेन घटकर्मक प्रेरणा विषयीभूत आनयन रूप व्यापारः। नाम कश्चन वृद्धः प्रयोजकः सः कथयति घटमानय, तद्वाक्यं श्रुत्वा कनिष्ठः एतादृशपदार्थः कश्चन तेन वृत्तिः गृहीता, घटपदस्य कुत्र शक्तिः कुत्र वृत्तिः अम्बुग्रीवादिमते तादृशपदार्थः आनय इति तत्र आवापोद्वावाभ्याम् इत्यादिकं सर्वम् आचार्यैः निरूपितं। तर्हि तद्दृष्ट्या तत्र शाब्दबोधः जायते। तर्हि एतादृशबोधं प्रति वृत्तिज्ञानस्य कारणत्वम् अस्ति चेदपि गिरिः भुक्तम् अग्निमान् देवदत्तेन वह्निना सिञ्चति घटः कर्मत्वम् आनयनं कृतिः। एतादृशानि वाक्यानि सर्वस्यापि क्रमेण विवरणं तत्र यदा शाब्दबोधकारणानि उच्यन्ते तदानीम् उच्यते। तर्हि एतावत्पर्यन्तं वृत्त्याश्रयः शब्दः स्फोटात्मकः, वृत्तिः त्रिविधा इत्येतत् सर्वं निरूप्य तदुत्तरं यथा तत्र यतोहि आरम्भः तत्रैव जातः तद्धर्मावच्छिन्न इत्यादि, तर्हि कार्यकारणभावः कश्चन प्रकल्पितः शाब्दबोधरूपकार्यं प्रति वृत्तिज्ञानं वृत्तिविशिष्टज्ञानं हेतुः इत्यादिकं। तस्मात् एतादृशकारणसत्त्वेपि केषुचित् स्थलेषु कदाचित् बोधः न स्यात्, बोधोदयः न भवति। यथा तत्र गिरिः उक्तम् अग्निमान् देवदत्तेन वह्निना सिञ्चित् घटः कर्मत्वम् आनयनं कृतिः एतादृशरीत्या कश्चन जातः। तत्र गिरिः इति पदस्य कुत्र शक्तिः इत्यादिकं, नाम गिरिः इत्युक्ते पर्वते शक्तः इत्यादिकं ज्ञायते। भुक्तम् इति कर्म यत्किञ्चित् इति क्रियायां यत्किञ्चित् कर्म, अग्निमान् अग्निः अत्र अस्ति अस्य अस्ति अस्याम् इति अस्य वा इति एतादृशरीत्या तत्र पर्वतः वह्निमान् यथा उच्यते तर्हि पर्वतो वह्निमान् वा महानसो वा अग्निमान् इति नाम अग्निः यत्र वर्तते समवायेन तत्र तादृश तत्र संयोगः तत्र उच्यते। एवं च अग्निमान् ततः परं देवदत्तेन इति, देवदत्तः कश्चन कर्तृविशेषः मांसपिण्डविशेषः। प्रत्येकमपि पदस्य यद्यपि वृत्तिः कुत्र इति अस्माभिः ज्ञायते, तथापि एतादृश वाक्यश्रवणेन अथवा संघातश्रवणेन शाब्दबोधः जायते वा, सर्वम् इतस्ततः भवति, असामञ्जस्यम्। एवमेव वह्निना सिञ्चति, तत्र पामरोऽपि जानाति वह्निना सेकः कर्तुं न शक्यते। कुतः? तत्र द्रवद्रव्यत्वं यत्र वर्तते तादृशधर्मः यत्र वर्तते तत्रैव तद्वारा एव सेकादिकं कर्तुं शक्यते, जलः पयः इत्यादिकं, जलं पयः इत्यादिकं। तर्हि वह्निना सिञ्चति इत्यत्रापि बोधः न भवति, कदाचित् भवति, तत्र पश्यामः कथमिति। अनन्तरं घटः कर्मत्वम् आनयनं कृतिः इति केनचित् प्रयुज्यते। घटः इति अर्थः ज्ञायते, तत्र कर्मत्वम् अस्ति। तत्र नैयायिकैः अपि तत्र वार्यते कथं शाब्दबोधो न इति, तस्मिन् प्रसङ्गे चिन्तयामः। परन्तु इदानीं घटः तत्र कर्मत्वं वर्तते, आनयनं कृतिः, आनयनं कृतिः इत्युक्ते नाम कश्चन वर्तते व्यापारविशिष्टः जनः, सः एतादृशं व्यापारं कुरुते यत्नं कुरुते इति। तर्हि एतत् सर्वम् अस्ति चेदपि शाब्दबोधो जायते वा? न जायते। तर्हि तत्र शाब्दबोधस्य बाधः दृश्यते। तत्र किं वा कारणं? तत्र केनचित् कारणेन भवितव्यम्। अतः शाब्दबोधं प्रति यद्यपि वृत्तिज्ञानस्य मुख्यतया कारणता वर्तते चेदपि सहकारी शाब्दबोधसहकारी कारणानि कानिचन वर्तन्ते। तद्विषये इदानीं ग्रन्थकारेण आरभ्यते। शाब्दबोधसहकारी कारणानि आकांक्षा योग्यता आसक्ति तात्पर्याणि, चतुर्विधानि तत्र व्यक्तानि। आकांक्षा योग्यता आसक्ति तात्पर्याणि। तर्हि इदानीं सहकारी कारणत्वं नाम किं परिष्कृत्य ज्ञातव्यम्। तत्र व्याख्यानेषु वर्तते तत् किमित्युक्ते मुख्यकारणजन्यकार्यजनकत्वे सति मुख्यकारणभिन्नत्वम्। मुख्यकारणजन्यकार्यजनकत्वे सति
मुख्यकारणभिन्नत्वं सरलमेव, तत्र किमपि नास्ति, परिष्कृतमेव किञ्चित्। नाम शाब्दबोधरूपकार्यं प्रति मुख्यकारणं किं? वृत्तिज्ञानम्, एवं किल? तद्भिन्नत्वम् अत्र अस्माभिः आनेयं। तर्हि मुख्यकारणं यद् वर्तते वृत्तिज्ञानं शाब्दबोधं प्रति, तादृशकारणजन्यं यत् कार्यं शाब्दबोधः, तस्य जनकत्वे सति, तस्य जनकं यद् भवति किं? वृत्तिज्ञानं यद् वर्तते। अतः यथा तत्र वृत्तिज्ञानं कारणं, तद्वत् जनकत्वम् अत्रापि स्यात्। कुत्र? सहकारिकारणम्। एतादृशं मुख्यकारणभिन्नत्वं च। तर्हि एतद्वयं निवेशनीयं। किं? मुख्यकारणजन्यकार्यजनकत्वे सति। तर्हि मुख्यकारणजन्यकार्यं शाब्दबोधः, तस्य जनकं, शाब्दबोधस्य जनकं नाम येन जन्यते शाब्दबोधः कथं जायते? वृत्तिज्ञानेन। एवम् अतः तज्जनकत्वे सति यथा तत्र वृत्तिज्ञाने कारणता अथवा जनकता, तद्वदत्रापि एवं सति मुख्यकारणभिन्नत्वम् अन्वयः। एवं समस्या नास्ति किल? अवगम्यते? एतादृश तर्हि शाब्दबोधरूपकार्यं प्रति मुख्यकारणं नाम वृत्तिज्ञानं, तेन जन्यं यत् कार्यं शाब्दबोधः, तस्य मुख्यकारणजन्यकार्यस्य जनकं यथा तत्र वर्तीयं तद्वत् तत्र आकाङ्क्षादिषु, इदानीम् आकाङ्क्षा, योग्यता, आसत्यं, तात्पर्याणि इत्यादि वर्तन्ते, तत्रापि वर्तते जनकत्वं। तत्त्वे सति वृत्तिज्ञानरूपमुख्यकारणभिन्नत्वमपि एवम् एतादृशरूप तदुच्यते सहकारिकारणत्वम् इति। अस्तु, तर्हि एतादृशरीत्या उक्त्वा ततः परं प्रथमं यद् उपन्यस्तं किं? शाब्दबोधसहकारिकारणानि आकाङ्क्षा। आकाङ्क्षा इत्युक्ते वाक्यसमयग्राहिका आकाङ्क्षा। किं लिखितं? वाक्यसमयग्राहिका आकाङ्क्षा। वाक्यं नाम कीदृशम् इत्युक्ते अर्थसमापकपदसमूहः। अर्थसमापकपदसमूहः वाक्यम् इत्यतः उच्यते। तर्हि तत्र अर्थसमापकपदसमूहस्य नाम एकार्थबोधक अखण्डस्य, यतोहि अस्माकं वाक्यस्फोटः मुख्यः। रामः ग्रामं गच्छति इति समुदितस्य यः वाक्यार्थबोधः जायते, तादृशवाक्यं यद् वर्तते अर्थसमापकपदसमूहः, तस्य एकार्थबोधजनक अखण्डस्य वा यः समयः इत्युक्ते सङ्केतः, वाक्यसमय इति अस्ति, समयः नाम सङ्केतः, तस्य ग्राहिका नाम बोधजनयित्री आकाङ्क्षा। ग्राहिका इत्यत्र ग्रहधातोः ज्ञानमिति अर्थः, नुल् प्रत्ययस्य जनकमिति अर्थः। एवं तर्हि ज्ञानजनकं, ज्ञानजनयित्री आकाङ्क्षा इति कृत्वा। एवं तर्हि वाक्यसमयग्राहिका आकाङ्क्षा एतादृशशाब्दबोधसहकारिकारणमिति इत्याख्या इति तात्पर्यं। तर्हि वाक्यसमयग्राहिका आकाङ्क्षा सा च एकपदार्थज्ञाने तदर्थान्वययोग्यार्थस्य यज्ञानं तद्विषय इच्छा अस्यान्वय्यर्थः कः इत्येवं रूपा पुरुषनिष्ठैव इति। किमर्थम् एषा पङ्क्तिः आरब्धा इत्युक्ते अत्र कश्चन प्रश्नः भवति। ओहो, आकाङ्क्षा इत्यनेन किं सामान्यतया उच्यते? तथा अस्माभिः परस्परं राज्ञः पुरुषः इत्यत्र आकाङ्क्षा निरूप्यते मन्यताम्। तर्हि पुरुषः इत्युक्ते कस्य, राज्ञः इत्युक्ते किं, स्वम् इत्यादि रीत्या आकाङ्क्षाया निरूप्यते। तर्हि आकाङ्क्षा इत्युक्ते इच्छारूपा किल? तर्हि आकाङ्क्षा हि यत्किञ्चित् विषयक इच्छारूपा। आकाङ्क्षा यत्किञ्चित् विषयक इच्छारूपा भवति। तर्हि नाम किञ्चिन्निष्ठविषयता निरूपिता, नाम विषयता कुत्र भवति? विषये। यत्किञ्चित् विषयिणी इच्छा नाम किञ्चिन्निष्ठविषयतानिरूपित विषयितावद् विषयितावद् इच्छा अपरपर्याया सा आकाङ्क्षा इति। तर्हि सा तावत् सङ्केतग्राहिका कथं भवितुमर्हति इति प्रश्नः। तो एतैः कथम् आरब्धं? सा च एकपदार्थज्ञाने तदर्थान्वययोग्यार्थस्य यज्ञानं तद्विषय इच्छा अस्य अन्वय्यर्थः कः इत्येवं रूपा पुरुषनिष्ठैव। तर्हि पुरुषनिष्ठा इति कथम् इत्युक्ते तस्मादेव तत्र अयं प्रश्नः कृतः। आकाङ्क्षा तावत् यत्किञ्चित् विषयक इच्छारूपा भवति, नाम किञ्चिन्निष्ठविषयता निरूपिता विषयितावदिच्छा अपरपर्याया, सा च इच्छारूपा आकाङ्क्षा कथं वा सङ्केतग्राहिका भवितुमर्हति चेत् तस्मादेव एषा पङ्क्तिः आरब्धा। नाम सा आकाङ्क्षा एकस्य कस्यचित् पदस्य अर्थस्य ज्ञाने सति, नाम इदानीं किञ्चित् पदं प्रयुक्तं, तस्य पदस्य यः अर्थः तस्य ज्ञानानन्तरं नाम तस्य यः अर्थः भवति, तस्य अर्थस्य ज्ञानं जातं।
ततः परम् अस्य अन्वय्यार्थः कः नाम तस्य अन्वययोग्यः यः अर्थः तस्य ज्ञानं तत्र यः विषयः तज्ज्ञानविषयिणी इच्छा। इदानीं तण्डुल पचति इति वर्तते इति मन्यताम्। पचति इति प्रयुज्यते चेत् तदानीं का आकांक्षा जायते? कः पचति कं पचति, कर्तृ आकांक्षा वा कर्माकांक्षा वा जायते। तर्हि पचति इति पदश्रवणानन्तरं पाकानुकूलः व्यापारः इति उच्यते। तर्हि तादृशव्यापारवान् पुरुष व्यापाराश्रयः कः? फलं भवति विक्लित्तिः, तर्हि विक्लित्याश्रयः कः? फलाश्रयः इत्यादि रीत्या अस्माकं तत्र आकांक्षा जायते किल। तर्हि इदानीं तत्र इदानीं पचति इत्युक्ते तण्डुलं पचति इत्यादि नाम यस्य अन्वययोग्यः पदार्थः तत्र भवितुम् अर्हति तस्यैव अन्वयः क्रियते। अन्यादृश इदानीं पाषाणं पचति इति वक्तुं शक्यते वा? नास्ति। अत एव तत्र किमुक्तं? सा च एकपदार्थज्ञाने, कस्यचित् एकस्य पदार्थस्य ज्ञानं जातम्। एकपदार्थज्ञाने तदर्थ अन्वययोग्यार्थस्य, तदर्थ अन्वययोग्यः यः अर्थः अपरः पदार्थः तस्य यद् ज्ञानं तद्विषय इच्छा, अस्य अन्वय्यार्थः कः? अस्य अन्वयी अर्थः कः? नाम अत्र इदानीं पचति इत्युक्तं चेत् तत्र अन्यः अर्थः पदार्थः केन रूपेण योग्यः इति, तत्तु इदानीं कर्तृरूपेण वा कर्मरूपेण वा तत्र योग्यता यस्य वर्तते तदानीं देवदत्तः तण्डुलं पचति इत्यादि रीत्या आकांक्षा शाम्यते। अतः तत्र उक्तम् अस्य अन्वय्यर्थः कः इत्येवं रूपा पुरुषनिष्ठा एव। तत्र किमुक्तं? पुरुषनिष्ठा एव। तथापि तस्याः स्वविषये अर्थे आरोपः। तत्र अन्यदपि पश्यन्तु। इदानीं घटम् इति पदस्य ज्ञानं जातं, नाम घटम् इति प्रयुज्यते, द्वितीयान्ततया मया उच्यते, घटः इति नो, घटम् इत्युक्तं। तर्हि घटमिति श्रवणात् घटपदोत्तरद्वितीयाश्रवणात् तत्र घटकर्मकम् इति किञ्चित् ज्ञायते। तर्हि आनयनं वा नयनं वा यत्किञ्चित् तत्र आकांक्षा या काचित् जायते किल। तत्र इदानीं घटमिति पदप्रयुक्ते घटकर्मकम् इति पदार्थज्ञाने जाते, नाम घटः प्रकृते कर्मरूपेण इति उपस्थितम् इति अस्माभिः ज्ञातं। तदानीम् एतदर्थनिरूपित तात्पर्यविषयीभूत संसर्गेण सम्बन्धरूपयोग्यतावतः अर्थस्य इत्युक्ते यद् ज्ञानं भवति, नाम अत्र नयनं वा आनयनं वा किं योज्यते, एतादृशरीत्या यद् ज्ञानं भवति तादृशविषयिणी इच्छा आकांक्षा। तर्हि तादृशविषयिणी इच्छा कुत्र वर्तते? पुरुषनिष्ठैव। तो इच्छा द्वेष यत्न इत्यादिकं सर्वम् आत्मरूपधर्मः खलु, आत्मनः धर्मः खलु। अतः पुरुषनिष्ठैव इति। तस्मात् अनन्तरम् एवमेव घटम् आनय इति, घटम् आनय इति यदा उच्यते तदानीं तत्र पदार्थद्वयस्य ज्ञानं जातम्। एवं तत्रापि अस्माभिः आकांक्षा निरूप्यते यदा राज्ञः पुरुषः इत्यत्रापि तदग्रे आगमिष्यति। राजापि पुरुषम् अपेक्षते, आकांक्षते, पुरुषोऽपि राजानम् इत्यादि रीत्या। तर्हि यदा एकपदार्थस्य ज्ञाने सति तदर्थान्वययोग्यार्थस्य यज्ञानं तद्विषय इच्छा आकांक्षा इति उच्यते चेत् इदानीं पूर्वं तु घटमिति प्रयुक्तम्, इदानीं घटमानय इत्यादिकम् इति प्रयुज्यते चेत् तदानीं द्वयोः पदार्थयोः ज्ञानं जातम्। एवं पूर्वं किं प्रयुक्तं? घटमिति, तदानीं तस्य अन्वय्यर्थः कः इति कश्चन पदार्थान्तरेण केनचित् तस्य अन्वयः कृतः। इदानीम् एकपदार्थज्ञाने इति खलु उक्तमासीत्, प्रकृते घटम् आनयति उक्तं। तर्हि द्वयोः पदार्थयोः ज्ञानं जातं। तथा सति आकांक्षायाः स्वरूपं यदुक्तं भवतः पूर्वम् एकपदार्थज्ञाने तदर्थान्वययोग्यार्थस्य इत्यादि, तद् न घटते खलु। तर्हि कथम् इत्युक्ते एतादृश उक्तरूपायाः आकांक्षायाः तत्र अभावात् शाब्दबोधो न स्यात् इति आपत्तिः। तर्हि तत्र उच्यते एकपदार्थज्ञाने इत्यस्य एकपदार्थज्ञानमात्रे कस्य पदार्थस्य ज्ञानं जातं चेदपि तत्र अन्वेतुं योग्यः, तेन अन्वेतुं योग्यः यः पदार्थान्तरं तस्य अन्वयः अस्माभिः तत्र इष्यते इति रीत्या तस्मात् तेन एकपदार्थमात्रज्ञानानन्तरम् इत्यर्थकरणेनापि एकपदार्थज्ञानमात्रेपि सा भवति इति वक्तुं शक्यते।
तस्मात् यदा तत्र एकपदार्थ ज्ञानमात्रेणापि आकांक्षा भवति चेत् पदार्थद्वयस्य वा ततोपि अधिकस्य ज्ञानमस्ति चेत् आकांक्षा स्वतः तत्र वर्तते एव, तत्र विप्रतिपत्तिरेव नास्ति। एवं किल, यदा राज्ञः पुरुषः इत्युक्ते तत्र राजा केन सम्बन्धेन पुरुषपदार्थे अन्वयति, राजपदार्थः पुरुषपदार्थस्य राजपदार्थे केन सम्बन्धेन अन्वय इत्यादिकं स्वस्वामिभावसम्बन्धः इति आकांक्षा स्वतः तत्र स्पष्टैव। अतः एकपदार्थज्ञाने इति कथनेन यत्र पदार्थद्वयस्य वा ततोप्यधिकस्य ज्ञानं जातं चेत् तत्र हानिः कापि नास्ति इति तात्पर्यम्। एवम् अतः सा च एकपदार्थज्ञाने तदर्थान्वययोग्यार्थस्य ज्ञानं तद्विषय इच्छा अस्य अन्वय्यर्थः कः इत्येवं रूपा पुरुषनिष्ठैव। अतः तत्र एकपदार्थज्ञाने इति यद्दलं वर्तते तस्मात् तत्र एकस्य पदार्थस्य ज्ञानमात्रे इति अर्थः न स्वीकार्यः। यत्र पदार्थद्वयस्य ततोपि अधिकस्य ज्ञानं वर्तते तर्हि तत्र तु स्वतः आकांक्षा वर्तते एव, यतोहि अस्माभिः अन्वयः वक्तव्यः खलु। अत एव तादृशं वाक्यम् आरम्भे प्रदर्शितं, किं किरिहि भुक्तम् अग्निमान् देवदत्तेन, तत्र परस्परं तादृशं न सम्भवति इति हेतोः तत्र शाब्दबोधो न जायते। प्रकृते घटमानय राज्ञः पुरुषः इत्यादिषु जायते एव। ततः तर्हि इदानीम् अस्य अन्वय्यर्थः कः इति यदुक्तम्, अस्य नाम एकपदार्थ ज्ञाते इति उक्तं किल, एकपदार्थ ज्ञाने इति। तर्हि अस्य नाम विदितस्य, अस्य अन्वय्यर्थः इदानीं घटम् इत्युक्ते कम्बुग्रीवादिमतः पदार्थस्य ज्ञाने जाते, घटकर्मकम् इति ज्ञानं जातं। तर्हि तस्य विदितार्थस्य अन्वयी अनुगामी अन्वेतुं योग्यः अर्थः कः इत्यादि रीत्या तत्र अर्थः अस्माभिः वर्णनीयः। अतः एषा च आकांक्षा नाम इच्छारूपा एव किल, एतादृश इच्छा विषया इति, तद्विषये इच्छा इति। तर्हि सा च इच्छा किन्निष्ठा भवति, पुरुषनिष्ठा, यतोहि आत्मनः खलु धर्मः इति हेतोः आत्मनः धर्मत्वात् सा पुरुषसम्बद्धा भवति। अतः पुरुषनिष्ठा एव इति एवकारः तत्र प्रयुक्तः। तर्हि पुरुषनिष्ठा एव इति एवकारेण किं तात्पर्यं तत्र ग्रन्थकारस्य? सामान्यतया सः इत्येवं रूपा पुरुषनिष्ठा इति वक्तुं शक्नुयात्। पुरुषनिष्ठा एव इति किमर्थं तत्र एवकारः प्रयुक्तः इत्युक्ते तेन तस्याः पदादिनिष्ठत्वं निराकृतं। कथं पश्यन्तु, इदानीं पुरुषनिष्ठा एव तेन पदनिष्ठत्वं विषयतासम्बन्धेन इति आचार्यैः निरूपितं। स्वाश्रयपदविषयकत्वम् इत्यादि विषये तत्सर्वम् आगतं, तत् किञ्चिदेव शृणोमि। इदानीं पुरुषनिष्ठा एव सा आकांक्षा इति चेत् कश्चन व्यवहारः भवति। इदानीम् अग्रे तत्र सा पङ्क्तिः अस्ति मूले, अयमर्थः अर्थान्तरमाकाङ्क्षति इति व्यवहारात्, तथापि तस्याः स्वविषये अर्थे आरोपः। पुरुषनिष्ठा एव इत्युक्त्वा तथापि तस्याः स्वविषये अर्थे आरोपः कुतः? तत्र हेतुः वर्तते अयमर्थः अर्थान्तरमाकाङ्क्षति इति व्यवहारात् इति। ओहो, इदानीं पुरुषनिष्ठा भवति सा आकांक्षा, तर्हि अयं व्यवहारः एव न सङ्गच्छते। कः व्यवहारः? अयमर्थः अर्थान्तरम् आकाङ्क्षति, सः व्यवहारः कर्तुं न शक्यते। तस्मात् तत्र समाधानमेवम् उच्यते, यद्यपि सा पुरुषनिष्ठा एव तथापि तस्याः स्वविषये अर्थे आरोपः क्रियते। स्वविषये नाम आकांक्षा विषये, अर्थे आरोपः नाम समवायसम्बन्धेन अर्थे आरोपः क्रियते। विषयतासम्बन्धेन तु सा अर्थे वर्तते एव। अस्य अन्वय्यर्थः कः इति तत्र विषयः यः भवति, तत्र विषयतासम्बन्धेन सा तत्र वर्तते एव अर्थे। अतः एवं रीत्या तस्याः पदनिष्ठत्वं निराकृतम्। अवगतं किल? स्पष्टमेव। विषयः भवति चेत् पुनः पृच्छन्तु। एवं च आकांक्षा आरोपणमेव अभिधानपर्यवसानम् इति अग्रे लिखिते। इदमेव अभिधानपर्यवसानमित्युक्ते इति। इदमेव अभिधानपर्यवसानं नाम आकांक्षा आरोपणमेव। इदम् इति शब्देन आकांक्षा आरोपः इत्युच्यते। आरोपः कृतः खलु इदानीं स्वविषये अर्थे आरोपः इति। तर्हि इदमेव नाम आकांक्षा आरोपणमेव अभिधान
अभिधान पर्यवसानमिति नाम अर्थोपस्थितेः परिसमाप्तिः तत्र भवति इति तात्पर्यं। तत्र पर्यवसानम्। अत्र अर्थे इव पदेपि आकांक्षा आरोपः भवतु, यतोहि कश्चन व्यवहारः तत्र प्रदर्शितः हेतुत्वेन। कः? अयमर्थः अर्थान्तरम् आकाङ्क्षति। एवं तर्हि स्वविषये अर्थे तु आरोपः क्रियते। एवं स्वविषये अर्थे आरोपः क्रियते चेत् पदेपि भवितुमर्हति वा आरोपः इत्युक्ते अर्थे इव पदेपि आकांक्षा आरोपः भवतु इति तु नालोचनीयं। यतोहि अर्थबोधोत्तरमेव आकांक्षायाः उदयः जायते, ततः प्राक् तु न। तदेव तत्र लिखितं पदे तु नारोपः। पदे तु नारोपः अर्थबोधोत्तरमेव आकांक्षा उदयात्। इदानीं कश्चन वर्तते घटमानय इति प्रयुक्तं। तर्हि घटमानय इति प्रयुक्ते सत्यपि विस्मृतवृत्तिकः स्यात् कदाचित्। स्मृतवृत्तिकस्यापि न बोधः इति प्रतिपादितं किल। तर्हि घटपदस्य कुत्र वृत्तिः इति न जानाति, आनयनरूपव्यापारः कः इत्यपि न जानाति। एवं तादृशः कश्चन अस्ति चेत् अर्थः यदि न ज्ञायते, पदस्य यः अर्थः पदार्थ एव ज्ञायते, पदार्थज्ञानं नास्ति चेत् कथं वा तस्य पुनः तत्र प्रवृत्तिः भवेत्। अतः पदे तु नारोपः, पदं तु तेन श्रुतम्, अर्थं नैव जानाति। अतः अर्थबोधोत्तरमेव आकांक्षा उदयात्। यदा तस्य अर्थबोधः जायते ततः परमेव आकांक्षा उदेति। घटम् इत्युक्ते घटकर्मकं, तर्हि इतः परं किं? नयनं वा आनयनं वा? घटं स्फोटनं किं कर्तव्यम् इति तस्य मनसि ततः परम् आकांक्षायाः उदयः जायते, ततः पूर्वं तु न। तस्माद् अर्थे एव आरोपः भवतु, पदे तु आरोपः कर्तुं न शक्यते। ओहो, भवता एवम् उच्यते पदे तु नारोपः अर्थबोधोत्तरमेव आकांक्षा उदयात्, तर्हि पदं साकांक्षं कथमुच्यते? अन्यः व्यवहारोऽपि अस्ति। यथा अर्थः अर्थान्तरम् आकाङ्क्षति इति व्यवहारः दृश्यते, तद्वत् पदं साकांक्षम् इत्यपि अस्ति किल। पदं साकांक्षम्। तर्हि तत्र पदं साकांक्षम् इति व्यवहारः कथम् इत्युक्ते तत्र किं वक्तव्यं? पदं साकांक्षम् इत्यस्य तु साकांक्षार्थबोधकम् इत्यर्थे तत्र लक्षणा क्रियते। एवं तदेव तत्र लिखितं साकांक्षार्थबोधकम् इत्यर्थकं। साकांक्षार्थबोधकं नाम पदम् इत्युक्ते अर्थबोधसहितं यदा उपतिष्ठते तदानीमेव तत्र आकांक्षा जायते। तस्माद् अर्थे एव आरोपः न तु पदे। अतः पदं साकांक्षम् इति व्यवहारोऽपि लाक्षणिकः व्यवहारः। एवं अत एव तत्र भाष्यं प्रमाणयति। नागेशस्य इदमेव तत्र वैशिष्ट्यं भवति। आचार्यैरपि उक्तं यत्र कुत्रापि नागेशः यत्किञ्चित् प्रमाणयति इत्युक्ते भाष्यात् प्रमाणम् आनयति। तत्र स्वोक्तं वा अन्योक्तं वा इति न स्वीकरोति। भाष्ये अस्ति चेत् भाष्यकारस्य अस्माकं परमप्रामाण्यमिति हेतोः झटिति स्मरति कुत्र किम् अस्ति इति तादृशं। तर्हि इदानीं पदं साकांक्षमिति साकांक्षार्थबोधकम् इत्यर्थकं। तर्हि साकांक्षार्थबोधकम् इत्यर्थे लक्षणा क्रियते। तर्हि पदम् इत्युक्ते पदं साकांक्षम् इत्युक्ते सार्थं पदमिति। अस्तु, तर्हि साकांक्षार्थबोधकं नाम आकांक्षा विषयः यः अर्थः तस्य बोधकं पदमिति तात्पर्यं। तत्र लक्षणम्। एवं सति किं जातं? पदे आकांक्षा आरोपे। तर्हि पदे तु आकांक्षा आरोपः न क्रियते, अर्थे एव भवितुमर्हति। तत्र भाष्यविरोधो, यदि पदे आकांक्षा आरोपः क्रियते चेत् भाष्यविरोधोऽपि स्यात्। अतः एतस्मिन् अर्थे एतदर्थं भाष्यस्य तत्र उपन्यासं करोति। भाष्यम् उपन्यस्यति। कथं? तदुक्तं समर्थसूत्रे भाष्ये परस्परव्यपेक्षां सामर्थ्यमेके। कः पुनः शब्दयोर्वपेक्षा न ब्रूमः शब्दयोरिति किं तर्हि अर्थयोरिति। समर्थसूत्र भाष्ये उक्तं किं? परस्परव्यपेक्षां सामर्थ्यमेके। केषाञ्चन मतं नैयायिकानां। तत्र व्यपेक्षावादिनः नैयायिकाः मीमांसकाः, अस्माकं तु तत्र वैयाकरणानां एकार्थीभावबोधकत्वं तत्र सर्वत्रापि वृत्तौ स्वीक्रियते।
अतः तद्विषये न गच्छामः। इदानीं प्रकृते कथं तस्य उपयोगः इत्युक्ते परस्परव्यपेक्षां सामर्थ्यमेके अन्ये। का पुनः शब्दयोर्व्यपेक्षा न ब्रूमः शब्दयोरिति किं तर्हि अर्थयोरिति। अत्र परस्परव्यपेक्षा नाम परस्पर आकांक्षा इत्यर्थः। का पुनः शब्दयोर्व्यपेक्षा इत्युक्ते तत्र परस्परव्यपेक्षा नाम परस्पर आकांक्षा इत्यर्थः। एवं च अनेनापि भाष्येण किं स्पष्टं तत्र अग्रे कण्ठरवेण उक्तं भाष्यकृता किं तर्हि अर्थयोरिति। अर्थयोरेव साकाङ्क्षत्वं। तस्मात् आकांक्षा अर्थयोरेव भवितुमर्हति न तु शब्दयोः। तेन न पदे नापि शब्दे वा आरोपः आकाङ्क्षायाः अपि तु अर्थे एव। तत्रैव अग्रे भाष्ये राज्ञः पुरुषः इत्युक्ते राजा पुरुषमपेक्षते ममायम् इति भाष्यकारेण भाष्यकृता इदं प्रतिपादितं। राज्ञः पुरुषः इत्युक्ते राजा पुरुषमपेक्षते ममायं पुरुषोऽपि राजानमपेक्षते अहमस्य इति परस्परम् आकाङ्क्षा। तर्हि कयोः जातः? अर्थयोः। राजपदवाच्यः यः अनन्तरं पुरुषपदवाच्यः अर्थः। तयोः अर्थयोः पदार्थयोः इदानीं तत्र आकाङ्क्षा वर्तते। शब्दानां वाच्यार्थं प्रति विशेषणत्वाद् अर्थबोधोत्तरमेव जिज्ञासा उदयात् अर्थे आरोपः न तु पदे इति अस्य भाष्यस्य तात्पर्यम्। अतः शब्दानां वाच्यार्थं प्रति शब्दानां वाच्यः कः भवति? अर्थः। तर्हि वाच्यार्थं प्रति विशेषणत्वात् शब्दाः विशेषणं। तर्हि शब्दानां वाच्यार्थं प्रति विशेषणत्वात् अर्थबोधोत्तरमेव जिज्ञासा उदयः इति कृत्वा अर्थे आरोपः न तु पदे। अस्तु। तर्हि मध्ये पश्यन्तु इदानीम् आगतं खलु पदं साकाङ्क्षम् इति नैयायिकाः कथयन्ति। मध्ये आगतं चेत् स्मृतस्य उपेक्षानर्हत्वम् इति कृत्वा प्रसङ्गात् तत् किञ्चित् विवेचनीयम्। नैयायिकाः किं कथयन्ति नाम तेषां मते शक्तं पदम् इति सर्वं श्रवणं कुर्मः। नैयायिकास्तु घटमित्यत्र आधेयतासम्बन्धेन घटप्रकारककर्मताविशेष्यकं घटनिष्ठकर्मत्वम् इति बोधं प्रति अव्यवहितोत्तरत्वसम्बन्धेन अम्पदवत्वम् एव आकाङ्क्षा तत्स्मरणं शाब्दबोधे कारणम् इत्याहुः। मुक्तावल्याम् अन्यत्र च अयं वर्तते विषयः। घटम् इति वर्तते। नैयायिकानां मते शक्तं पदम्, अस्माकं वैयाकरणानां सुप्तिङन्तं पदं, सुबन्तं तिङन्तं च एवं किल। नैयायिकाः किं कथयन्ति? शक्तम् इत्युक्ते शक्तिः अस्य अस्ति, अस्मिन् अस्ति इति हर्षाद्यजन्तः। तर्हि शक्तिमत् पदमिति तात्पर्यं, यत्र शक्तिः वर्तते। तर्हि इदानीं घट इति या प्रकृतिः तत्रापि काचित् शक्तिः वर्तते। सम्बुग्रीवादिमति शक्तमित्येव खलु। गकार अकार टकार अकार इति या अनुपूर्वी, तस्याः अनुपूर्व्याः उच्चारणेन कश्चिदर्थः उपतिष्ठते सम्बुग्रीवा एवं किल। तर्हि घटपदस्य नाम घट इति प्रातिपदिके प्रकृतिमात्रस्य तदपि शक्तम्। अम् इति यद्वर्तते प्रत्ययानामपि केचन अर्थाः भवन्ति किल। तर्हि अम् इति पदस्य कर्मत्वम् इति अर्थः ते कथयन्ति। तर्हि इदानीं घट इति प्रकृतिः, अम् इति कर्मत्वम् इति प्रकृतिप्रत्ययोः यौ अर्थो वर्तते, तयोः परस्परम् आकाङ्क्षावशात् अन्वयः जायते। तस्मात् घटमित्यत्र, परन्तु तत् कर्मत्वं कुत्र वर्तते? घटे एव किल। तर्हि कर्मत्वमिति बोधः, तर्हि कर्मत्वविशेषकबोधः। तर्हि एतत् अत्र किं क्रियते तैः? घटमित्यत्र आधेयतासम्बन्धेन घटप्रकारककर्मताविशेष्यकम्। इदानीं घट इति यद्वर्तते आधेयकः आधारः कः? तर्हि इदानीं कर्मत्वं कुत्र वर्तते? तर्हि आधारः आधेयः कथं निरूपणीयं? आधेयः खलु। तर्हि घटनिष्ठ घटप्रकारक, तर्हि घटमित्यत्र आधेयतासम्बन्धेन घटप्रकारककर्मताविशेष्यकं
घटनिष्ठकर्मत्वम् इति बोधः जायते। इदानीं घट अम् इति अनयोः पदयोः परस्परम् आकाङ्क्षावशात् तेषां मते, अस्माकं मते घट इत्यस्य कर्मत्वं नाम तत्र अर्थः कश्चन नास्ति, द्वितीयायाः अपि पृथगर्थः नास्ति, यतोहि अस्माकं विभक्तीनां द्योतकत्वम् इति सिद्धान्तः सर्वम् अग्रे आगच्छति। तस्मात् तत्र ते किं कथयन्ति, परन्तु कदा अव्यवहितोत्तरत्वसम्बन्धेन उच्चारणीयम्। इदानीं घट इति उच्चारितं, कालान्तरे पुनः दशनिमेषेभ्यः परम् अम् इति उच्चार्यते चेत् घटम् इति बोधः न भवति। अतः किं कथयन्ति, घटप्रकारककर्मताविशेष्यकं घटनिष्ठकर्मत्वम् इति बोधं प्रति अव्यवहितोत्तरत्वसम्बन्धेन अम् पदवत्वम् एव आकाङ्क्षा। अमपद्वत्वम्, अम् इत्यत्र कर्मता वर्तते खलु, तेन कर्मता सूच्यते। अम् प्रत्ययस्य कर्मत्वम् अर्थः इति कथयन्ति। तत्स्मरणं शाब्दबोधे कारणं। यदा एवं स्मरणं जायते तदेव तत्र शाब्दबोधे कारणं, तेन घटकर्मकम् एतादृशरीत्या बोधः जायते। तर्हि कथम् इत्युक्ते, इतोपि पश्यन्तु, येन पदेन विना यस्य पदस्य अन्वय अननुभावकत्वं तेन पदेन सह तस्य आकाङ्क्षा। येन पदेन विना यस्य पदस्य अन्वय अननुभावकत्वं, तत्र किञ्चित् पदमुच्चारितम्, अन्यत् किञ्चित् पदं तत्र उच्चार्यते, तद्विना यदि तस्य अन्वय अननुभावकत्वं तदानीमेव तेन पदेन सह आकाङ्क्षा। इदानीं घट इति वर्तते, अम् इति वर्तते, द्वयोरपि पदत्वं तैः स्वीक्रियते। तस्मात् तत्र येन पदेन विना यस्य पदस्य अन्वय अननुभावकत्वं तेन पदेन सह तस्य आकाङ्क्षा मिलित्वा इदानीं घटम् इति जायते। क्रियापदं विना कारकपदं नान्वयबोधं जनयति, तेन तस्य आकाङ्क्षा इति वदन्ति। इदानीं क्रियापदं विना कारकपदं नान्वयबोधं जनयति। इदानीं क्रियापदं नास्ति किमपि, तर्हि कारकपदम् अन्वयबोधं न जनयति। तस्मात् इदानीं घटमिति उच्चारितं चेत् ततः परम् आनय, नय, यत्किञ्चित् तत्र वक्तव्यं, पश्य इत्यादि। इत्युक्ते इदानीं येन पदेन विना यस्य पदस्य अन्वय अननुभावकत्वं, किमर्थम् एतदुच्यते इत्युक्ते पदं साकाङ्क्षम् इति आरब्धं ग्रन्थकारेण। तर्हि तस्य पृष्ठभूमौ अस्माभिः द्रष्टव्यं नैयायिकानां मतम्। अतः येन पदेन विना यत्पद अभावप्रयुक्तं यस्य पदस्य, येन पदेन विना इत्यस्ति किल, या विना पुनः अभावार्थकं, तर्हि यत्पद अभावप्रयुक्तं यस्य पदस्य अन्वयबोध अजनकत्वं तत्पदसमभि व्याहृत तत्पदत्वम् आकाङ्क्षा इत्यर्थः। इत्युक्ते इदानीं यत्पद अभावप्रयुक्तं यस्य पदस्य अन्वयबोध अजनकत्वम्। इदानीं केवलं घटम् इत्युक्तं चेत् घटकर्मकम् इति मात्रं बोधः जायते, ततः परं किम्, इतोपि आकाङ्क्षते किल, आकाङ्क्षा नैव शान्ता। तर्हि तत्र क्रियापदं किञ्चित् प्रयोक्तव्यं। तर्हि यस्य पदस्य अन्वयबोध अजनकत्वं तत्पदसमभिव्याहृत तत्पदत्वम् आकाङ्क्षा। तर्हि इदानीं नय, आनय, पश्य इत्यादि किञ्चित् योजनीयं, सा एव आकाङ्क्षा। अत एव तत्र कारकस्य प्रयोगे क्रियायाः आकाङ्क्षा जायते। रामम् इति उच्यते चेत् रामं किम्, आह्वय, प्रेषय इति किमपि, पश्य, एतत् सर्वं भवति खलु। तस्मात् यथा राज्ञः पुरुषः इत्यादौ पुरुषपद अभावप्रयुक्तम्, इदानीं राज्ञः इति मात्रं प्रयुक्तं, तर्हि राज्ञः इत्युक्ते राजपदोत्तरषष्ठी तत्र श्रूयते, तस्याः सम्बन्धः अर्थः। सम्बन्धः इत्युक्ते 100 षष्ट्यर्थाः, तत्र सम्बन्धः इत्युक्ते बहुविधः भवति, स्वस्वामिभावसम्बन्धः, जन्यजनकभावसम्बन्धः इत्यादि रीत्या बहुविधसम्बन्धाः तत्र वर्तते। अत एव आर्था, यौनाः, मोक्षाः इति 100 षष्ट्यर्थाः। तस्मात् शेषे षष्टि, नाम अन्यत् सर्वं यदुक्तं तद्विहाय, यानि कारकाणि उक्तानि तद्विहाय यद् वर्तते तत्र सः शेषार्थः षष्ट्या उच्यते। तस्मात् राज्ञः इत्यत्र या षष्टिः श्रूयते ततः परं काचित् आकाङ्क्षा उदेति। राज्ञः इत्युक्ते किम्, तत्र षष्ट्याः कश्चन अर्थः भवति खलु। किम् इत्युक्ते इत्यादौ पुरुषपदाभावप्रयुक्तं, तर्हि इदानीं पुरुषपदं नैव प्रयुक्तं, तस्मात् राज्ञः पुरुष इत्यादौ पुरुषपदाभावप्रयुक्तं षष्ट्यन्तराजपदस्य अन्वयबोध असमर्थत्वम्। इदानीं राज्ञः इत्युक्तं चेत् राज्ञः किम् इति आकाङ्क्षा तु उदेति, परन्तु राजा तत्र स्वं वर्तते, राजनिष्ठाया स्वामिता वर्तते,
तर्हि राजनिष्ठाया स्वामिता तस्याः बोधः न जायते राज्ञः इति कथनमात्रेण। यदा पुरुषः इति प्रयुज्यते तदानीं तत्र स्वस्वामिभावसम्बन्धः कश्चन वर्तते, तर्हि राजनिष्ठ स्वामिता निरूपित स्वदावान् पुरुषः इति एतादृशरीत्या बोधः कश्चन जायते एवं। तस्मात् इदानीं पुरुषपदाभावप्रयुक्तं षष्ठ्यन्त राजपदस्य अन्वयबोध असमर्थत्वम्, अतः राजपदसमभिव्याहृत पुरुषपदत्वम् आकाङ्क्षा। राजपदसमभिव्याहृत इति श्रूयते खलु, स्वसमभिव्याहृत पदनिष्ठौ शक्त्युद्बोधकत्वं, समभिव्याहृतं नाम सहोच्चारितत्वम्। अतः राजपदसमभिव्याहृतं, राजपदेन सह उच्चारितं यत् पदं पुरुषपदं तत् पदवत्वम् आकाङ्क्षा इति तदपि प्रयोक्तव्यं। यदा पुरुषपदं विना राज्ञः इति षष्ट्यन्तं पदं प्रयुज्यते तदा राज्ञः इति षष्ट्यन्तस्य अन्वयबोधस्य असामर्थ्यं। कुत्र अन्वेति, कथं केन सम्बन्धेन अन्वेति इति वक्तुं न शक्यते। यतः षष्ठ्याः स्वस्वामिभावः सम्बन्धत्वम्। यावता पुरुषपदस्य प्रयोगः नैव क्रियते तावता राज्ञः इति षष्ट्यन्तस्य कुत्र अन्वय इति वक्तुं न शक्यते। अतः राजपदसमभिव्याहृततया पुरुषपदप्रयोगे सा अन्वय आकाङ्क्षा शाम्यति। एवमेव घटम् इति नैयायिकैः प्रयुक्तं तदारब्धम्। घटम् इत्यत्र घटपदस्य अम्पदाभावप्रयुक्तम् अन्वयबोध असमर्थत्वम् असामर्थ्यम् इति तात्पर्यम्। अतः घटपद समभिव्याहृत अम्पदत्वम् आकाङ्क्षा। यदा तदुच्चार्यते तदानीमेव घटकर्मकम् इत्येतावान् अर्थः आयाति, तदुत्तरं काचित् आकाङ्क्षा उदेति। श्रवणेन तत्र कर्मत्वम् अस्ति चेत् का क्रिया तत्र प्रयोक्तव्या इति, योग्या क्रिया इति तदिदम् उक्तमेव। नैयायिकाः अम् प्रत्ययस्यापि, यतोहि तत्रापि काचित् शक्तिः वर्तते कर्मत्वरूपा शक्तिः। अस्माभिस्तु किम् उच्यते, द्वितीयायाः कर्म इति अर्थः। नैयायिकाः किं कथयन्ति, द्वितीयायाः कर्मत्वम् अर्थः, तदपि ज्ञातव्यं। सूत्रं किमस्ति अस्माकं पाणिनेः सूत्रं, कर्मणि द्वितीया, एवं किल, न तु कर्मत्वे द्वितीया। तर्हि इदमेव अनुशासनम् अस्माकं प्रमाणं, द्वितीयायाः कर्म अर्थः न तु कर्मत्वम् इत्यादिरीत्या। नैयायिकाः तथा कथयन्तु नाम तेषां मते शक्तं पदम् इत्यादिरीत्या। अस्माकं तु विभक्त्यर्थः सर्वोऽपि द्योतकः। तस्मात् कर्मत्वादयः ये अर्थाः सन्ति ते प्रकृतेरेव। अस्मिन् प्रसङ्गे सुबर्थवादः यदा आयाति अत्रापि विभक्त्यर्थः तदानीं कदाचित् चर्चा स्यात्, लघुमञ्जुषायां वर्तते। सर्वापि शक्तिः द्रव्यनिष्ठैव, तत्र शक्तिः कारकं वा शक्तिमत् नाम द्रव्यं कारकं वा इति प्रसङ्गः कश्चन आगतः। तर्हि शक्तिः कारकं वा शक्तिमत् कारकं वा इति कृत्वा सिद्धान्ते तु शक्तिशक्तिमतोरभेदः इति कृत्वा शक्तेरपि कारकत्वं शक्तिमतः द्रव्यस्यापि कारकत्वं। तर्हि ये विभक्तिप्रत्ययाः सन्ति तेषां द्योतकत्वं केन रूपेण उच्यते इत्युक्ते तदेव स्वस्वमभिव्याहृत इत्यादिरीत्या। द्योतकत्वं नाम किम् उक्तं, पूर्वमागतं खलु, स्वस्वमभिव्याहृत पदनिष्ठ शक्तिव्यञ्जकत्वं शक्त्युद्बोधकत्वम् इति। तर्हि स्वं नाम यथा तत्र उपसर्गः इत्यादिकं निपातानां द्योतकत्वम् इत्युक्तं, तत्समभिव्याहृतं पदं भवति इति पदं प्रभवति इत्यत्र। तन्निष्ठाया शक्ति नाम धातोरेव या शक्तिः जननरूपा, एतादृशरीत्या सः बोधः तस्याः शक्तेः उद्बोधकत्वम् इत्यादिरीत्या तत् समन्वयः क्रियते। तद्वत् प्रकृतेपि इदानीं घटः इति अस्ति एवं। तत्र घटः इति कम्बुग्रीवादिमान् कश्चन पदार्थविशेषः यः अस्ति तत्रैव सर्वाः अपि कारकशक्तयः सन्ति। कर्मत्वादयः शक्तयः तत्रैव सन्ति। यदा यदा यः यः प्रत्ययः क्रियते विभक्ति तदा तदा तस्य तस्य अर्थस्य प्रतीतिः। तर्हि तत्र अन्वयव्यतिरेकं कल्पयित्वा वाचकत्वं वा इत्युक्ते नैव। अत एव तत्र शक्तिः कारकं वा शक्तिमत्कारकं वा इत्यादिकम् आरब्धं पदः। यथा तत्र घट एक एव, प्रथमायाः अपि कारकविभक्तित्वं तत्र सूचितम् अस्ति इति क्रियायाः अध्याहारेण। अस्तिर्भवन्ति परः अप्रयुज्यमानोऽप्यस्ति इति
लटः नाम अस्तेः प्रयोगः तत्र वर्तते, सर्वत्र कर्तुं शक्यते इति मत्वा घटः अस्ति इत्यत्र घटकर्तृक इत्यनुकूलः व्यापारः इति एतादृशरीत्या बोधः जायते। तत्रैव यदा घटः अस्ति, अस्तु घटो जायते इति घटम् आनय इति प्रयुक्तं, तर्हि या कर्मत्वरूपा शक्तिः वर्तते सा अपि घटनिष्ठैव। यदा अम्प्रत्ययः योज्यते तदानीं सा शक्तिः व्यज्यते, शक्तिः भवति नाम अम्प्रत्ययः द्योतयति तां शक्ति। घटेन जलमाहर इत्यत्र करणत्वरूपा शक्तिः द्योत्यते ता इत्यनेन। घटाय तादर्थ्ये चतुर्थी वा यत्किञ्चित् पुनः अथवा विपुराय गां ददाति इत्यत्र तथा। घटात् जलं स्रवति तत्र अपादानत्वरूपा शक्तिः। घटे जलं निदेहि इत्यत्र अधिकरणत्वरूपा शक्तिः। तत्तत् प्रत्ययस्य प्रयोगे सा शक्तिः तत्र द्योत्यते। अतः अस्माकं विभक्तीनां द्योतकत्वम्। तस्मात् कर्मत्वादयः सर्वेपि अर्थाः प्रकृतेरेव, विभक्तिप्रत्ययस्तु तद्योतकाः इति। अस्तु, तर्हि ते कथयन्ति खलु नैयायिकाः किम् इत्युक्ते यत्पदाभावप्रयुक्तम् अन्वय अननुभावकत्वादिकं यदुक्तं नाम प्रयुक्तत्वं नाम कारणाभावात् कार्याभावः इति। कारणाभावात् कार्याभावः। इदानीं कारणं नास्ति कार्यमपि न जायते। यथा शाब्दबोधं प्रति वृत्तिज्ञानं कारणमित्युक्तं, वृत्तिज्ञानं नास्ति चेत् नाम कारणं नास्ति चेत् कार्योत्पत्तिरपि न भवति। यथा घटं प्रति कारणं किं हृद् इति समवायेन। हृद् अस्ति चेत् घटः जायते, नास्ति चेत् न जायते इति खलु कार्यकारणभावः यथा उच्यते। तर्हि इदानीं यत्पदाभावप्रयुक्तम् इति प्रयुक्तशब्दः वर्तते, तस्य अर्थः इत्युक्ते कारणाभावात् कार्याभाव इत्याकारकप्रतीतिर्बोधकः स्वरूपसम्बन्धविशेषः कश्चन। अननुभावकत्वं नाम तादृशसम्बन्धार्थस्य द्योतकम् इति। यथा राज्ञः पुरुषः इत्यत्र राजसम्बन्ध्यभिन्नपुरुषः इत्याकारकः बोधः जायते। राजसम्बन्ध्यभिन्नः पुरुषः इत्याकारकः यः बोधः जायते तत्र एतादृश शाब्दबोधं प्रति, एतादृश एव खलु शाब्दबोधः, राजसम्बन्ध्यभिन्नपुरुषः एतादृश शाब्दबोधरूपकार्यं प्रति आकाङ्क्षायाः कारणत्वम्। यदा पुरुषपदं विना षष्ठ्यन्तं नाम राजपदं प्रयुज्यते तदा राजपदसमभिव्याहरत पुरुषपदत्वरूपकारणीभूत आकाङ्क्षायाः अभावात् तादृश पुरुषपदाभावप्रयुक्त षष्ठ्यन्त राजपदस्य अन्वय बोध असमर्थत्वाद् राजसम्बन्ध्यभिन्नपुरुष इत्येतादृश आकारक रूप शाब्दबोधः न जायते। एवं किल सामान्यशब्दैः वक्तव्यं चेत् इदानीं किं प्रयुक्तं किम् उक्तम् अस्माभिः यत्पदाभावप्रयुक्तम् अन्वय अननुभावकत्वादिकं। तत्र प्रयुक्तत्वं नाम कारणाभावात् कार्याभावः। कारणं नास्ति तर्हि कार्यमपि न स्यात्। तर्हि इदानीं राज्ञः पुरुषः इत्यत्र राजसम्बन्ध्यभिन्नः पुरुषः इति बोधः कदा जायते यदा राजपद समभिव्याहृत पुरुषपदं नाम राज्ञः इति षष्ठ्यन्तं पदं यदा प्रयुज्यते तत् समभिव्याहृततया सहोच्चारितं पदं पुरुषः इति पदं प्रयुज्यते। यदि तन्नास्ति चेत् एतादृशरीत्या एतादृश आकारक शाब्दबोधः नोदेति। कुतः पुरुषपद यत्पदाभावप्रयुक्तम् अन्वय अननुभावकत्वादिकं। तर्हि पुरुषपदाभावप्रयुक्तम् अन्वय अननुभावकत्वादिकं यद्वर्तते तादृशं कारणं तत्र नास्ति। पुरुष राज्ञः इति उच्यते चेत् पुरुषः इत्यपि प्रयोक्तव्यं, तदानीमेव परस्परम् आकाङ्क्षा शाम्यते, तदानीमेव बोधः। अतः आकाङ्क्षायाः कारणत्वं किमर्थमेवम् उच्यते कार्यकारणभावः इत्युक्ते यद्यपि तत्र वृत्तिज्ञानं कारणम् इति प्रतिपादितं तथापि मुख्यकारणभिन्नत्वे सति शाब्दबोधरूपकार्यं यद्वर्तते जन्यं तादृशजन्यतानिरूपितजनकत्वं तत्रापि आकाङ्क्षादिषु अपि वर्तते इति कृत्वा
अस्यापि कारणत्वं वक्तव्यं किल आकाङ्क्षायाः। अतः तादृशपुरुषपदाभावप्रयुक्तषष्ठ्यन्त राजपदस्य अन्वयबोध असमर्थत्वात् राजसम्बन्धभिन्नपुरुष इत्येतादृश कार्यरूपशाब्दबोधः न जायते। एवञ्च एतादृशः कार्यकारण नाम कारणाभावात् कार्याभाव इत्याकारक प्रतीतिबोधकः स्वरूपसम्बन्धविशेषः यः वर्तते सः राजपुरुषयोः वर्तते। तस्मात् तैः एतादृशरीत्या आकाङ्क्षायाः स्वरूपं मुक्तावल्यादिषु प्रतिपादितम्। अतः यत्पदाभावप्रयुक्त यत्पदस्य अन्वय अननुभावकत्वम् इत्यादिना नैयायिकमते इदं फलितं इत्युक्ते पदानि एव साकाङ्क्षाणि। तैः किं पदानि एव साकाङ्क्षाणि इति प्रतिपादितं, तदर्थमिदं प्रतिपादितं। परन्तु अस्माकं भाष्यविरोधः भवति यदि एवम् उच्यते, पदानि साकाङ्क्षाणि यदि इति उच्यते तर्हि अस्माकं भाष्यविरोधः इति कृत्वा ग्रन्थकारेण किमुक्तं, पदं साकाङ्क्षम् इति साकाङ्क्षार्थबोधकमित्यर्थकं तदुक्तं समर्थसूत्रे भाष्ये परस्परव्यपेक्षां सामर्थ्यमेके का पुनः शब्दयोर्व्यपेक्षा न ब्रूमः शब्दयोरिति किं तर्हि अर्थयोः। तर्हि अर्थ एव साकाङ्क्षत्वम्, अर्थस्यैव साकाङ्क्षत्वमिति। अन्यदपि तर्हि अन्यत् एतावता किम् आयातम्, आकाङ्क्षा अर्थयोरेव भवति न तु पदयोः इति अनेन प्रतिपादितम्। एतादृशकथनस्य किं फलितमित्युक्ते तत्र अग्रे लिखति, कीदृश जिज्ञासोत्थापकं च एकपदार्थे अपरपदार्थव्यतिरेकप्रयुक्तस्य अन्वयबोधाजनकत्वस्य ज्ञानमिति तद्विषये तादृश अन्वयबोधाजनकत्वे अपि आकाङ्क्षा इति व्यवहारः फलितं। नाम एवं भाष्येण स्पष्टीकृतं, परस्परव्यपेक्षां सामर्थ्यमेके का पुनः शब्दयोर्व्यपेक्षा न ब्रूमः शब्दयोरिति किं तर्हि अर्थयोः तेन कीदृश जिज्ञासा उत्थापकम् एकपदार्थे अपरपदार्थ व्यतिरेक नाम अभावप्रयुक्तस्य अन्वयबोधाजनकत्वस्य ज्ञानमिति तद्विषये तादृशान्वयबोध अजनकत्वेपि आकाङ्क्षा इति व्यवहारः। यथा एकपदार्थे इदानीं गाम् इति वर्तते, गां नय आनय इति युज्यते। तर्हि एकपदार्थे नाम गाम् इत्येतावन्मात्रेण कस्य उपस्थितिः, गोपदं कुत्र शक्तं, शासनादिमति एवं किल, गोपदं शासनादिमति, शासनादिमत्वं गोर्लक्षणमिति उक्तं किल। तर्हि गाम् इत्येतावन्मात्रेण शासनादिमत्पदार्थे ज्ञाते अपरपदार्थस्य नाम नयपदार्थस्य यः व्यतिरेकः अभावः, नयपदार्थविषयकज्ञानाभावः, तत्प्रयुक्तस्य अन्वयबोध अजनकत्वस्य नाम शब्दजन्यबोधजनकत्वस्य अभावस्य गोपदार्थे वर्तमानस्य ज्ञानम् आकाङ्क्षा उत्थापकम्। नाम आकाङ्क्षा उत्थापकम् इत्युक्ते इदानीम् अर्थयोरेव इति वक्तव्यं किल, अर्थयोः इति प्रतिपादनीयं चेत् गाम् इति उच्चारिते केनचित् प्रयोजकेन यदा उच्यते गाम् इति, तर्हि इदानीं तत्र आकाङ्क्षा उदेति। यदि सा गोपदार्थं जानाति, पुनः अम्पदार्थस्यापि नाम अम् इति विभक्तिः योज्यते चेत् कर्मत्वम् इति अर्थः भवति इति यदा सः गोकर्मकम् इत्यादिकं जानाति चेत् यावता नयपदार्थज्ञानं तस्य नास्ति, तर्हि एतावता तद् नय इति किमपि नोक्तं, तर्हि तस्य आकाङ्क्षा उदेति। एतदेव एतादृशज्ञानाभावः। तर्हि तत् कथयति, ईदृशजिज्ञासोत्थापकं च एकपदार्थे, एकपदार्थे नाम गो इति पदार्थे, गाम् इति एतावन्मात्रेण शासनादिमत्पदार्थे ज्ञाते अपरपदार्थव्यतिरेक, अपरपदार्थस्य नाम नयपदार्थस्य व्यतिरेकः नाम यः अभावः नाम ज्ञानाभावः, साक्षात् अभावः इत्युक्ते ज्ञानाभावः, नयपदार्थस्य अभावः इत्युक्ते इदानीम् एतावता न प्रयुक्तं ज्ञानाभावः। तर्हि ज्ञानाभावः तत्प्रयुक्तस्य अन्वयबोध अजनकत्वस्य, यावता नय आनय इत्यादिकं न प्रयुज्यते तर्हि केन रूपेण अन्वयः कर्तव्यः इति अन्वयेन यः बोधः जायते, एतादृशं प्रयुक्तं चेत् द्वयोरपि अन्वयः भवति,
पदार्थयोः तदानीं कश्चन बोधः जायते। तादृशबोधस्य अजनकत्वस्य नाम शब्दजन्य यदा शब्दः प्रयुक्ते चेदेव खलु कश्चन अर्थः उत्पद्यते। तस्मात् शब्दजन्यबोधजनकत्वाभावस्य गोपदार्थे वर्तमानस्य ज्ञानं, गोपदार्थे वर्तमानं यद् ज्ञानं कर्मत्वरूपिणं तत्र आकांक्षा उत्थापकम्। इदानीं गाम् इति प्रयुक्तं चेत् ततः परं किं कर्तव्यं? गां नय वा आनय वा बधान इति किञ्चित् प्रयोक्तव्यं किल। एतादृशं ज्ञानम् उत्थापकम्। तद्विषये लिखति तद्विषये तादृश अन्वयबोध अजनकत्वेपि आकांक्षा इति व्यवहारः। तर्हि तद्विषये नाम सम्बन्धबोध अजनकतारूपज्ञानविषये नाम एतादृशसम्बन्धः अनयोर्वर्तते, गोपदार्थस्य नयपदार्थस्य अनयोः परस्पर अन्वयः नाम सम्बन्धः खलु इदानीं अस्माभिः स्थापनीयः। तर्हि एतादृशसम्बन्धबोध अजनकतारूपज्ञानविषये एतावता तादृशं ज्ञानं नोत्पन्नं यदा तस्य अभावः वर्तते, नयपदार्थस्य उपस्थितिः नास्ति, तद् न प्रयुक्तं। तर्हि सम्बन्धबोधाजनकतारूपज्ञानविषये तादृश अन्वयबोध अजनकत्वे, तादृश अन्वयबोध अजनकत्वे नाम आकांक्षाजनकी भूत आकांक्षारूप आकांक्षायाः जनकत्वमस्ति खलु एतादृशबोधं प्रति। तर्हि आकांक्षाजनकीभूतज्ञानविषय तादृशं ज्ञानं किञ्चित् जायते। ज्ञानमित्युक्ते बोधः। तत्र यः विषयः नाम गोपदार्थनिष्ठ अन्वयबोध जनकत्वाभावे आकांक्षा इति व्यवहारः। तर्हि आकांक्षाजनकीभूत नाम तादृश अन्वयबोध अजनकत्वे आकांक्षा इति व्यवहारः अस्ति खलु। तत्र आकांक्षाजनकीभूतज्ञानविषय गोपदार्थनिष्ठ अन्वयबोधजनकत्वाभावे इदानीं गाम् इति प्रयुक्तं तत्र तस्य तावत् केन पदार्थेन केन रूपेण अन्वयः कर्तव्यः इति नास्ति, सा एव आकांक्षा। तदानीमेव यदा तत्र नय आनय बधान इति उच्यते तदानीं किं भवति? आकांक्षा शाम्यते इति। इत्येतावत् पर्यन्तं प्रस्तुति यद्वा इति आरभते। तत्र किञ्चित् गमामः, पुनः आरभामः। एवं तर्हि एतावता तत्र आकांक्षायाः एकं स्वरूपं प्रदर्शितम्। आकांक्षा इति व्यवहारः कथम् इति। इदानीं यद्वा इत्यादिना पक्षान्तरमपि उपस्थाप्यते। इतः प्राक् किमुक्तम्? आकांक्षा नाम वाक्यसमयग्राहिका आकांक्षा, सा च पुरुषनिष्ठा एव इति प्रतिपादितं किल। तर्हि पूर्वम् आकांक्षायाः यत् स्वरूपमुक्तं तस्याः पुरुषनिष्ठत्वात् समवायेन अर्थे आरोपः कृतः। तथा सति आरोपकृतगौरवं मनसि निधाय पक्षान्तरमिदानीम् उपस्थाप्यते। अन्तः शास्त्रे पश्यन्तु, यदा कदापि पूर्वस्मिन् पक्षे अथवा यः कश्चन पक्षः उपस्थाप्यते अथवा सिद्धान्तः निरूप्यते मतत्वेन, तस्मिन् मते वा सिद्धान्ते वा किं काचित् न्यूनता भवति चेत् यद्वा इति उपस्थाप्यते, ततः परम् आरम्भः क्रियते। तर्हि पूर्वं यत् स्वरूपमुक्तम् आकांक्षायाः वाक्यसमयग्राहिका आकांक्षा, सा च पुरुषनिष्ठा एव। तस्मात् एवकारेण व्यवच्छेदः कृतः नाम पदे। अनन्तरम् अर्थे आरोपः समवायेन प्रतिपादितम्। एवं तेन पदे तावत् न भवति आरोपः इति। एवञ्च आरोपकृतगौरवं नाम अर्थे कथम् आरोप्यते खलु। तर्हि आरोपकृतगौरवं मनसि निधाय इदानीं पक्षान्तरं, तत्र तावत् एतादृशे गौरवं नैव भवति। तस्मात् पक्षान्तरम् उपस्थापयति। यद्वा उत्थापकता विषयता अन्यतर संबंधेन उभय संबंधेन वा अर्थांतर जिज्ञासा आकांक्षा। वाक्य समय ग्राहिका आकांक्षा, इदानीम् अर्थांतर जिज्ञासा आकांक्षा। तत्र अर्थांतर जिज्ञासा आकांक्षा इत्युक्त्वा
तत्र सम्बन्धद्वयस्य शेषः कृतः विशेषणत्वेन। किमित्युक्ते उत्थापकता सम्बन्धः, विषयता सम्बन्धो वा, उभयसम्बन्धो वा इति विशेषणम्। तर्हि यत्र लक्षणे नाम अर्थान्तरजिज्ञासा आकाङ्क्षा इति यद् लक्षणं पक्षान्तरत्वेन उपस्थापितः, तत्र सम्बन्धद्वय निवेशितम्। अर्थान्तर इत्यस्य नाम अन्यः अर्थः अर्थान्तर, एवं किल? तर्हि अन्यार्थविषयिणी जिज्ञासा आकाङ्क्षा इति सामान्यतया फलति। अन्यार्थविषयिणी जिज्ञासा, तत्र जिज्ञासायाम् अन्यार्थविषयिणी जिज्ञासा एव आकाङ्क्षा। तर्हि तत्र जिज्ञासायाम् उत्थापकता सम्बन्धो वा विषयता सम्बन्धो वा इति। तस्मात् कथम् आरब्धम्? उत्थापकता विषयता अन्यतर सम्बन्धेन अर्थान्तरजिज्ञासा इति एकं लक्षणम् आया। ततः परं किम्? उभयसम्बन्धेन वा। तर्हि उभयसम्बन्धेन नाम उत्थापकता विषयता उभयसम्बन्धेन वा अर्थान्तरजिज्ञासा आकाङ्क्षा। तर्हि लक्षणद्वयं सम्पन्नम् इदानीम्। अत्र ज्ञायते खलु, अत्र निरूपणस्य अपेक्षा नास्ति प्रायः। अर्थान्तर जिज्ञासा आकाङ्क्षा इति लक्षणं। तत्र सम्बन्धद्वयं निवेशितं। किम्? उत्थापकता विषयता अन्यतर सम्बन्ध उभयसम्बन्धो वा इति। तर्हि इदानीम् अर्थान्तर जिज्ञासा आकाङ्क्षा इति विशेष्य भागं स्वीकृत्य तत्र विशेषणम् उत्थापकता विषयता अन्यतर सम्बन्धेन अर्थान्तर जिज्ञासा इति एकं लक्षणं पर्यवस्यति। उत्थापकता विषयता उभय सम्बन्धेन अर्थान्तर जिज्ञासा आकाङ्क्षा इति फलति। कथमिति तत्र उदाहरणेन स्पष्टं भवति इति कृत्वा लिखति। आद्यम् इत्युक्ते उत्थापकता विषयता अन्यतर सम्बन्धेन इति यदुच्यते, तत्र उदाहरणम् आद्यं पश्य मृगो धावति इत्यत्र दर्शनार्थस्य कारक धावनाकाङ्क्षा उत्थापकत्वं धावनं तु तद्विषये एव। पश्य मृगो धावति मृगकर्तृक उत्कटकर्मक धावनकर्म नाम मृगकर्तृक उत्कटधावनकर्मक त्वत्कर्तृक दर्शनम् इति बोधः वैयाकरणानां मते। तस्मादेव तत्र एकवाक्यता सम्पद्यते। तर्हि मृगकर्तृक उत्कटधावनकर्मक त्वत्कर्तृक दर्शनम् इति यः बोधः वर्तते, तत्र दर्शनार्थस्य पश्य इति अस्ति किल, कृषिक्रिया। पश्य किम्? इदानीं भवतां कृते अहं कथयामि, पश्यन्तु। तर्हि भवन्तः कुत्र पश्यन्ति? अत्र वा पश्यन्ति, अत्र किमपि प्रदर्श्यते वा इति। तद्वत् पश्य इति उक्ते सति, त्वं पश्य इत्येव खलु तात्पर्यम्। उक्ते सति दर्शनार्थस्य कारकधावन आकाङ्क्षा उत्थापकत्वं केन किं द्रष्टव्यमिति समायाति। तत्र यदा मृगो धावति इति उच्यते, तर्हि धावनं मृगकृतकं यद् उत्कटधावनं वर्तते तद् द्रष्टव्यमिति। तत्र धावनक्रिया तत्र कर्मत्वेन अन्वेति। अस्माकं मते अयं विषयः तत्र भवद्भिः भूषणसारे अपि अधीतः स्यात्, पुनः धात्वर्थप्रकरणे आगमिष्यति। तदानीं तत्र विस्तरेण पश्यामः, चर्चयामः। इदानीं तु पश्य मृगो धावति इति दर्शनार्थस्य कारकधावन आकाङ्क्षा उत्थापकत्वं। यतोहि पश्य इति क्रिया, तर्हि तत्र कारकं यत्किञ्चित् कर्मकारकं स्यात्। किं कर्मक? दर्शनं। धावनं तर्हि उत्थापकत्वं, धावनं तु तद्विषयः। तर्हि कर्मत्वेन, तर्हि कर्मतायां विषयः कः? कर्मकदर्शनं, धावनकर्मकदर्शनम्। अतः धावनं तु तद्विषये एव इति। तर्हि दर्शनार्थस्य इति उक्तं खलु अत्र प्रकृते। पश्यन्तु, आद्यं पश्य मृगो धावति इत्यत्र दर्शनार्थस्य कारकधावनाकाङ्क्षा उत्थापकत्वं धावनं तु तद्विषये एव। तर्हि दर्शनार्थस्य इत्यत्र षष्ठ्यर्थः वर्तते निष्ठत्वं। तर्हि धावनरूपकारकविषयक आकाङ्क्षायाः उत्थापकत्वं दर्शननिष्ठम्। एवं कथं? धावनरूपकारकविषयक। धावनम् इत्युक्ते इदानीं कर्मकारकं किल, धावनक्रिया सा एव कर्मकारकत्वेन अत्र युज्यते। तर्हि धावनरूपकारकविषयक आकाङ्क्षायाः उत्थापकत्वं कुत्र वर्तते? दर्शननिष्ठं। दर्शनार्थस्य इति अस्ति खलु, षष्ट्याः निष्ठत्वमर्थः। इत्युक्ते यदा कश्चित् पश्य इति उच्चारयति
तदा अस्य दर्शनक्रियात्वेन किम् इति कर्मकारकविषयिणी जिज्ञासा भवति वा न वा? इदानीं भवतां कृते पश्यन्तु इति तर्हि किं द्रष्टव्यमिति भवतां मनसि आयाति, किं पश्यामः? ततः एवञ्च पश्यपदार्थः कारकधावनस्य आकाङ्क्षाम् उत्थापयति। पश्यपदार्थः इत्युक्ते पश्य इति पदस्य यः अर्थः तत्कर्तृक दर्शन अनुकूलः व्यापारः इति कश्चन अर्थः यः भवति, ज्ञानानुकूलः व्यापारः, किमपि त्वया ज्ञातव्यमिति इत्येतादृश आकारकं यद् ज्ञानं तत्र तर्हि तस्य मनसि जायते किं मया द्रष्टव्यं, किमहं पश्यामि इति। तस्मात् दर्शनक्रिया तर्हि पश्यपदार्थः कारकधावनस्य आकाङ्क्षाम् उत्थापयति। प्रकृते वाक्यं तथा अस्ति, नो चेत् घटं पश्य इति अस्ति चेत् तदानीं घटः इति वा वक्तव्यम्। अतः अत्र दर्शने परन्तु उभयसम्बन्धः इति वक्तव्यम्, अन्यत्र सम्बन्धेन इत्युक्तं खलु। तस्मात् तत्र एतादृश उदाहरणं स्वीकृतम्, एतादृशम् उदाहरणं स्वीकृतम्। अतः अत्र दर्शने कारकस्य धावनस्य उत्थापकता सम्बन्धेन आकाङ्क्षावैशिष्ट्यं सिद्ध्यति। तत्र किमुक्तम्? उत्थापकता विषयता अन्यतर सम्बन्धेन अर्थान्तर जिज्ञासा। यदा पश्य इति पदार्थस्य ज्ञानं वर्तते तर्हि अर्थान्तर जिज्ञासा जायते, तत्र उत्थापकता सम्बन्धेन वा विषयता सम्बन्धेन वा। तत्र उत्थापकता सम्बन्धेन कारकधावनस्य वैशिष्ट्यं सिद्ध्यति। इदानीम् आकाङ्क्षावैशिष्ट्यं धावने दर्शनस्य विषयता सम्बन्धेन वैशिष्ट्यं। धावने तु दर्शनस्य विषयता सम्बन्धेन वैशिष्ट्यम्। इदानीं धावनपदार्थः कडधावनं मृगकर्तृकं वर्तते इति तत्र धावनस्य तर्हि किं द्रष्टव्यं? धावनं द्रष्टव्यं, न तु मृगः द्रष्टव्यः। एवं नो चेत् पुनः तत्र वाक्यभेदापत्तिः इत्यादिकं बहु उपप्लवः एतादृश समस्या वर्तते, तत्सर्वं तत्र विचारयामः। तर्हि इदानीं धावनस्य विषयतासम्बन्धेन वैशिष्ट्यं। दर्शने कर्मत्वेन इदम् अन्वेति, तत्र विषयः कः? कर्मरूपविषयः धावनं। तर्हि विषयतासम्बन्धेन वैशिष्ट्यम्। एवञ्च पश्य इत्यत्र उत्थापकतासम्बन्धेन धावति इत्यत्र च विषयतासम्बन्धेन अन्यार्थविषयिणी जिज्ञासा अस्ति इति ज्ञायते। तदागतं खलु। इदानीं पश्यमृगो धावति इत्यत्र दर्शनार्थस्य कारकधावना आकाङ्क्षा उत्थापकत्वं, धावनं तु तद्विषयः। तर्हि उत्थापकता विषयता अन्यतर सम्बन्धेन अर्थान्तर जिज्ञासा आकाङ्क्षा। पश्य इति किम् आकाङ्क्षति? एतादृशपदार्थः तत्र कर्मत्वेन किमपि, पुनः तत्र विषयः कः इत्यपि। एवं तो हि इदानीं घटं पश्य इत्युक्ते पश्य इत्यस्य दृश्यधातोः अपि इदानीं प्रत्यक्षविषयः खलु घटः कर्तव्यः, तर्हि ज्ञानमेव अर्थः। तर्हि पुनः ज्ञाने कश्चन विषयः भवति, अत्र च कर्मत्वमपि अस्ति। तद्रीत्या पश्यमृगो धावति इत्यत्र पश्य इति पदार्थे ज्ञाते कारकधावनस्य आकाङ्क्षावैशिष्ट्यं केन सम्बन्धेन? उत्थापकता। ततः धावनं तु विषयतासम्बन्धेन वैशिष्ट्यं आप्नोति इति प्रथमस्य उदाहरणं। तस्मात् आद्यं पश्यमृगो धावति इत्यत्र दर्शनार्थस्य कारकधावनाकाङ्क्षा उत्थापकत्वं, धावनं तु तद्विषयः एव। अन्त्यन्तु इदानीं कथं निरूपितम्? उत्थापकता विषयता अन्यतर सम्बन्धेन उभयसम्बन्धेन वा। तर्हि अर्धभागः विशेषणविशेषयुक्तः अर्धभागः उत्थापकता विषयता अन्यतर सम्बन्धेन अर्थान्तर जिज्ञासा। द्वितीयम् उभयसम्बन्धेन, उभयसम्बन्धो नाम उत्थापकता विषयता अन्यतर नाम उत्थापकता विषयता सम्बन्धेन नाम उभयसम्बन्धेन अर्थान्तर जिज्ञासा आकाङ्क्षा इति द्वितीयं यद्वर्तते तस्य उदाहरणं तु पचति तण्डुलं देवदत्तः इत्यादौ क्रियाकारकयोः द्वयोरपि परस्परं तदुत्थापकत्वात् विषयत्वाच्च। तर्हि इदानीं पश्यन्तु, देवदत्तः तण्डुलं पचति इति प्रसिद्धं वाक्यं। पचति इति क्रिया, पाकानुकूलः व्यापारः, विकृत्यनुकूलः व्यापारः। पचति इत्युक्ते कः पचति, किं पचति, कं पचति जिज्ञासा सामान्यतया जायते। यदा सकर्मकः धातुः तदानीं कर्तृकर्म आकाङ्क्षा नियता इत्येव किल। यथा तत्र गच्छति इत्युक्ते कः गच्छति, कं गच्छति। यदा तु गच्छति इत्यत्रापि
कर्मत्वस्य अविवक्षा तर्हि अयं गच्छति इति सामान्यतया कुत्रापि गच्छेत् उत्तरदेशे संयोगानुकूलं व्यापारं करोति इति मात्रं तात्पर्यम् एवं किल। तर्हि इदानीं पचति तण्डुलं देवदत्तः इत्यादौ क्रियाकारकयोः द्वयोरपि परस्परं तदुत्थापकत्वात् तद्विषयत्वाच्च। नाम क्रियाकारकयोः इत्युक्ते पाकक्रियायाः तण्डुलरूपकर्मणः परस्परम् आकांक्षा उत्थापकत्वम् आकांक्षाविषयत्वम् उभयमपि अस्ति। पचति पचति इत्युक्ते कं पचति, कस्य पाकः क्रियते, उत्थापकता अपि वर्तते। पुनः कर्मरूपेण कर्मत्वेनापि तर्हि उभयथा आयाति। कथं? उत्थापकता विषयता। तर्हि कर्मत्वरूपेण विषय, तत्र विषयः कः? पाके कुल एव किल। तर्हि कर्मत्वेन तत्र उत्थापकत्वेन अनन्तरं विषयत्वेन, तर्हि उत्थापकता विषयता उभयमपि आयातम्। अतः पाकक्रियायाः तण्डुलरूपकर्मणस्य परस्परम् आकांक्षा उत्थापकत्वम् आकांक्षा विषयत्वम्। आकांक्षा उत्थापकत्वमपि अस्ति, आकांक्षा विषयत्वमपि अस्ति। तर्हि पचति इति क्रिया सा कर्मविषयिणीम् आकांक्षाम् उत्थापयति। देवदत्तः तण्डुलं च कारकद्वयं वर्तते अत्र। देवदत्तः तण्डुलः कारकद्वयम्, एकः कर्तृरूपकारकं, द्वितीयं रूप। तत्र क्रियाविषयिणी आकांक्षां यदा केवलं देवदत्तः तण्डुलम् इति तर्हि किं करोति? पचति वा, खादति वा, आनयति वा, पश्यति वा, करोति, क्षिपति वा? प्रसङ्गः ज्ञातव्यः किल। तर्हि यदा देवदत्तः तण्डुलम् इति उच्यते तर्हि काचित् क्रियाविषयिणी आकांक्षा अपि किं करोति? पचति इति प्रसिद्धिः वर्तते इति पुनः पुनः अस्माभिः तथा प्रयोगः क्रियते। परन्तु देवदत्तः तण्डुलम् इत्युक्ते तण्डुलस्य क्षणं सम्भवति वा? साक्षादेव यावता ओदनं न भवति, ओदनत्वेन निवृत्तिः न भवति, शक्यते वा? सुदामा भुक्तवान् किल कृष्णस्य प्रसङ्गे, तत्र किम् आसीत्? तण्डुलः एव। अतः ज्ञातव्यं भवितुमर्हति। तत्र भवान् जानीयात्, अहं न जानामि, यतोहि भवान् जगन्नाथस्वामी अनुगामी इति। अतः तर्हि तण्डुलं देवदत्तः तण्डुलं पश्यति, आनयति, नयति, पचति, क्षिपति, खादति, किं करोति? तर्हि तत्र क्रियाविषयिणी आकांक्षाम् उत्थापयति। एतत् कर्म नाम कारकद्वयं। तर्हि पूर्वोक्तसम्बन्धद्वयेन नाम उत्थापकता अनन्तरं विषयता, तत्र विद्यमान आकांक्षायाः शाब्दबोधे हेतुत्वाङ्गीकारेण एतादृशबोधः जायते। परन्तु इदानीं घटः कर्मत्वम्, अत एव तत्र अग्रे कथयति एतादृशसम्बन्धः किमर्थः स्वीकृतः इत्युक्ते अत एव नाम एतादृश पूर्वोक्तसम्बन्धद्वयनिवेशेन अर्थान्तरविषयिणी जिज्ञासा इति खलु। तत्र एतादृश सम्बन्धद्वयस्वीकारेणैव शाब्दबोधे नाम एतादृश आकांक्षायाः हेतुत्वमस्ति इति हेतोरेव घटः कर्मत्वम् आनयनं कृतिः इत्यतः घटमानय इतिवत् नान्वयबोधः। तत्र यदा अस्माभिः सहकारकारणानि कथं भवन्ति इत्यत्र प्रसङ्गे गिरिः भुक्तम् अग्निमान् देवदत्तेन घटः कर्मत्वम् आनयनं कृति वह्निना सिञ्चति उदाहरणानि प्रदर्शितानि। तत्र कथं बोधाभावः इति शाब्दबोधो न कुतः? सहकारिकारणस्य अभावात्। तर्हि प्रकृते इदानीं पश्यन्तु, घटः कर्मत्वम् आनयनं कृतिः इति व्यस्ततया विन्यस्य अस्माभिः प्रस्तूयते। घटः कर्मत्वं किञ्चित् सामान्यतया कया दृष्ट्या उच्चार्यते एवं? घटः तत्र आनयनरूपव्यापारे, आनयन इति व्यापारः कश्चन, तत्र घटस्य कर्मत्वं घटकर्मकम् आनयनं कर्तव्यम् इति धिया एवम् उच्चार्यते। घटः कर्मत्वम् आनयनं कृतिः। एवमेव रामः ग्रामं गच्छति इत्यत्र रामः कर्तृ, ग्रामः कर्म, गमन, गमनं कृतिः उत्तरदेशसंयोगानुकूलव्यापार एवम् उच्यते चेत् किं बोधः कस्यचित् जायते वा? तो भवति। अतः यथा रामः ग्रामं गच्छति
इति प्रयोगात् तादृशः रामकर्तृको ग्रामगमनम् उत्तरदेशसंयोगानुकूलः व्यापारः इति एतादृशः बोधः जायते। प्रकृते च देवदत्तः तण्डुलं पचति इत्युक्ते देवदत्ताभिन्नेककर्तृक तण्डुलकर्मक विक्लत्युनुकूल व्यापारः इति एतादृशः बोधः जायते। एवमेव घटमानय इत्यत्र घटकर्मक आनयन रूपव्यापारः इति एतादृशः समुदितार्थः ज्ञायते, वाक्यार्थबोधः जायते। तादृशः बोधः एतादृश न्यस्तप्रयोगे न भवति। कथं? घटः कर्मत्वम् आनयनं कृतिः इत्यतः घटमानय इतिवत् नान्वयबोधः। कुतः? आकांक्षाविरहात्। आकांक्षाविरहात् घटमानय इति विभक्त्यन्त आख्यातान्तयोरेव साकांक्षत्वाच्च। तत्र अर्थांतर विषयिणी जिज्ञासा इत्युक्तं खलु। तत्र उत्थापकता संबंधः विषयता संबंधो वा भवति। अन्यत्र संबंधेन अर्थांतर विषयिणी जिज्ञासा आकांक्षा इति। तर्हि एवं रीत्या यदा घटः, तर्हि पुनः तत्र यदा घटः इति प्रयुक्तं पुनः आकांक्षा नोदेति। उदेति वा? कर्मत्वं, कर्मत्वं किमपि स्यात् तत्रापि कदाचित् केवलम् अम् इति विभक्तेः यथा नैयायिकैः उच्यते। आनयनं व्यापारः वर्तते। कृतिः इति शाब्दबोधस्तु नैव भवति। प्रत्येकं पदस्य किञ्चित् अर्थः वर्तते। कृतिः इत्युक्ते यत्नः कश्चन इति, परन्तु परस्परम् अन्वयः जायते वा? कुतः? पदानां परस्परम् आकांक्षा नास्ति। यथा राज्ञः पुरुषम् आकांक्षते, पुरुषोऽपि राजानम् इति एतादृशरीत्या अत्र वक्तुं शक्यते वा? यदा तु घटम् आनय इति प्रयुज्यते तर्हि तदानीं समुदित नाम विभक्त्यन्त आख्यातान्तयोरेव साकांक्षत्वाच्च इति निरूपितम्। घटमिति सुबन्तं, विभक्त्यन्तं नाम सुबन्तं। यद्यपि विभक्तिः इति पदेन उभयोरपि ग्रहणमस्ति केन सूत्रेण? विभक्तिश्च इति सूत्रेण विभक्तिपदेन सुबन्त नाम सुप्तिङ्गोः उभयोरपि ग्रहणं। तथापि तत्र इदानीम् अतएव तेन किं विभक्त्यन्त इति प्रयुज्य आख्यातान्त इति पुनः प्रयुक्तं। नो चेत् विभक्त्यन्तयोः इत्युक्ते कदाचित्, अतः तेन स्पष्टं लिखितं विभक्त्यन्त आख्यातान्तयोरेव साकांक्षत्वाच्च। प्रकृते घटमिति सुबन्तम्, आनय इति तिङन्तम् इति उभयोरपि साकांक्षत्वात्। एवं रीत्या तर्हि अस्माकं मते तु एवं विभक्त्यन्त आख्यातान्तयोरेव साकांक्षत्वम् अस्ति। तस्मात् तत्र प्रकृते बोधः वार्यते, बोधः न जायते इति। नैयायिकाः किं कुर्युः? तेषां बोधः जायते वा? इदानीं कश्चन तादृश व्युत्पत्तिमान् वर्तते, मञ्जूषायामेव आगतं, लघुमञ्जूषायां तादृशः महदेव उत्पत्तिवान् कश्चन महान्, तस्य तथा बोधः जायते चेत् केन वा निवार्यते? कश्चन कथयति मम तु बोधः जातः घटमानय इति एतादृश उच्चारणेन, तर्हि तस्य निवारणं कर्तुं न शक्यते। अतः सः अन्यविषयः। तर्हि प्रकृते नैयायिकाः अपि एतादृशस्थलेषु, यतोहि तैरपि शाब्दबोधसहकारकारणानि एतानि अङ्गीकृतानि, आकांक्षा योग्यता आसक्ति इत्यादिकं, तर्हि तैः कथं वार्यते तदपि द्रष्टव्यं किल। अस्माकं तु एवमस्ति। तैः किं क्रियते? नैयायिकाः घटकर्मताबोधं प्रति घटपदोत्तरद्वितीयारूप आकांक्षाज्ञानं कारणं वा घटः कर्मत्वम् आनयनं कृतिः इत्यत्र शाब्दबोधो न। कर्मताबोधं प्रति इदानीं घटः इति प्रथमान्ततया प्रयुक्तं, तदुत्तरम् अम्प्रत्ययस्य यः अर्थः तेषां मते कर्मत्वम् इति प्रयुक्तं। परस्परम् अन्वयः भवति वा? इदानीं तत्र प्रथमान्ततया प्रयुक्तम्, अत्र पुनः कर्मत्वम् इति नैव भवति किल। तर्हि कर्मता, तर्हि तत्र घटमिति यादृश नाम घटकर्मकमिति बोधः ज्ञातव्यश्चेत् कर्मताबोधं प्रति किञ्चित् कार्यकारणभावं ते कल्पयन्ति। किं? कर्मताबोधं प्रति घटपदोत्तरद्वितीयारूप आकांक्षाज्ञानं कारणं। घटपदोत्तरद्वितीया यदि प्रयुक्ता, तत्र कर्मत्वम् इति साक्षात् तत्र द्वितीया नैव अम् इति न प्रयुक्तं, कर्मत्वम् इति प्रयुक्तम्। अतः यदा घटपदोत्तरद्वितीया श्रूयते तदानीम् आकांक्षा प्रकृतिप्रत्ययार्थः। तस्मात् तदानीं प्रकृत्यर्थः प्रत्ययार्थश्च अन्वेति परस्परम् आकांक्षावशात्, तदानीं घटकर्मकम् इति बोधः जायते। अतः